ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिं आधारं सर्वविद्यानां हयग्रीवं उपास्महे। अथ पञ्चमाध्यायस्य प्रथमः पादः प्राकृताच्छः उगवादिभ्यो यत् कम्बलाच्च संज्ञायां विभाषा हविरपूपादिभ्यः तस्मै हितं शरीरावयवाद्यत् खलयवमाशतिलवृषब्रह्मणश्च अजाविभ्यां आत्मन् विश्वजनभोगोत्तरपदात्खः सर्वपुरुषाभ्यां नढञौ माणवचकराभ्यां खञ् तदर्थं विकृतेः प्रकृतौ छदिरुपधिबलेर्ढञ् ऋषभोपानहोर्न्ययः चर्मणोऽन्य तदस्य तदस्मिन् स्यादिति परिखायाढञ् प्राग्वहतेष्ठञ् आह्लादगोपुच्छसङ्ख्यापरिमाणाट्ठक् असमासे निष्कादिभ्यः शताचटन्यतावशते सङ्ख्याया अतिशदन्तायाः खन् वतोरिड्वा विंशतित्रिंशद्भ्यां डून्नसंज्ञायाम् कंसाट्टिठन् शूर्पादनन्यतरस्यां समानविंशतिकसहस्रवसनादन् अध्यर्धपूर्वद्विगोर्लुगसंज्ञायां विभाषाकार्षापणसहस्राभ्यां द्वित्रिपूर्वान्निष्कात् भिस्ताच्च विंशतिकात्खः खार्यायीकन् पणपादमाशशताद्यत् षाणाद्वा द्वित्रिपूर्वादञ्च तेन क्रीतं तस्य निमित्तं संयोगोत्पातौ गोद्व्यचो सङ्ख्यापरिमाणाश्वादेर्यत् पुत्राच्छ च सर्वभूमिपृथिवीभ्यामनन्यौ तस्येश्वरः तत्र विदित इति च लोकसर्वलोकाठञ् तस्य वापः पात्रात्ष्ठन् तदस्मिन् वृद्ध्याय लाभशुल्कोपदादीयते पूरणाद्धाठन् भागाद्यच्च तद्धरति वहत्या वहति भाराद्वंशादिभ्यः वस्नद्रव्याभ्यां ठन्कनौ सम्भवत्यवहरति पचति आढकाचितपात्रात्खोन्यतरस्यां द्विगोहोष्ठंश्च कुलिजाल्लुखौ च सोऽस्यांशवस्नभृतयः तदस्य परिमाणम् संख्याया संयासङ्घसूत्राध्ययनेषु पङ्क्तिविंशतित्रिंशच्चत्वारिंशत्पञ्चाशत्षष्टिसप्तत्यशीतिनवतिशतं पञ्चदशतौ वर्गे वा सप्तनोऽन्युच्छन्दसि त्रिंशच्चत्वारिंशतोर्ब्राह्मणे संज्ञायां डन् तदर्हतीं छेदादिभ्यो नित्यं शीर्षच्छेदाद्यच्च दण्डादिभ्यः छन्दसि च पात्राद्घंश्च कडङ्गरदक्षिणाच्छ च
स्थाली बिलात् यज्ञत्विग्भ्याम् घकन्यौ पारायण तुरायण चांद्रायणं वर्तयति संशयमापन्नः योजनं गच्छति पथः स्खन् पन्थोण नित्यं उत्तरपथेनाहृतं च कालात् तेन निर्वृत्तं तमधीष्टो भृतो भूतो भावी मासाद्वयसि यत्खन्यौ द्विगोर्यप् षण्मासाण्यच्च अवयसिठंश्च समायाः खः द्विगोर्वा रात्र्यः संवत्सराच्च वर्षाल्लुक्च चित्तवति नित्यं षष्टिका षष्टिरात्रेण पच्यन्ते वत्सरान्ताच्छन्दसि सम्परिपूर्वात्खच तेन परिजय्य लभ्य कार्यसुकरं तदस्य ब्रह्मचर्यं तस्य च दक्षिणा यज्ञाख्येभ्यः तत्र च दीयते कार्यं भववत् व्युष्टादिभ्योन् तेन यथा कथा च हस्ताभ्यां नयतौ सम्पादिनी कर्मवेशाद्यत् तस्मै प्रभवति सन्तापादिभ्यः योगाद्यच्च कर्मणवुकञ् समयस्तदस्य प्राप्तं ऋतोरण् छन्दसि घस् कालाद्यत् प्रकृष्टेठञ् प्रयोजनं विशाखाषाढादण्मन्थदण्डयोः अनुप्रवचनादिभ्यश्चः समापनात् सपूर्वपदात् ऐकागारिकच्चौरे आकालिकडाद्यन्तवचने तेन तुल्यं क्रिया चेद्वतिः तत्र तस्येव तदर्हम् उपसर्गाच्छन्दसि धात्वर्थे तस्य भावस्त्वतलौ आचत्वात् नन्य पूर्वा तत्पुरुषादचतुरसङ्गतलवणवटयुधकतरसलसेभ्यः पृत्वादिभ्य इमनिज्वा वर्णदृढादिभ्यः श्यञ् च गुणवचनब्राह्मणादिभ्यः कर्मणि च स्तेनाद्यन्नलोपश्च सख्युर्यः कपिन्यात्योर्ढक् पत्यन्तपुरोहितादिभ्यो यक् प्राणभृज्जाति वयोवचनोद्गात्रादिभ्योऽन्य हायनान्तयुवादिभ्योऽन् इगन्ताच्च लघुपूर्वात् योपधाद्गुरूपोत्तमाद्वुञ् द्वन्द्वमनोज्ञादिभ्यश्च गोत्रचरणाच्छ्लाघात्याकारतदवेतेषु होत्राभ्यश्चः ब्रह्मणस्त्वः इति अष्टाध्यायी सूत्रपाठे पञ्चमाध्यायस्य प्रथमः पादः ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे।